सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अनतिदूरे आसीत् कश्चन आश्रमः। देवालयं द्रष्टुम् आगताः बहवः आश्रमम् अपि गत्वा तत्रत्यस्य महात्मनः आशीर्वादं प्राप्य प्रतिगच्छन्ति स्म। अथ कदाचित् केचन भक्ताः आश्रमम् आगताः। मध्याह्नसमयः आसीत् सः। अतः महात्मा तान् सर्वान् भोजनाय निमन्त्रितवान्। सर्वे भोजनाय उपविष्टाः। तदा महात्मा अवदत्, वयं तु मानवाः, किन्तु अस्माकम् आहारसेवनक्रमः पशूनाम् इव स्यात्। ततः अस्माकम् अपि हितं, समाजस्यापि उपकारः। एतस्य आशयः केनापि न ज्ञातः। कश्चन भक्तः अवदत्, महात्मवर्य, भवतः कथनस्य आशयः न अवगतः अस्माभिः इति। तदा महात्मा अवदत्, पशवः तदा एव खादन्ति यदा बुभुक्षा भवेत्। प्रभूते आहारे प्राप्ते अपि यावत् आवश्यकं तावत् एव खादन्ति ते। यस्य यादृशः आहारः भगवता विहितः तमेव सेवन्ते ते। सिंहः कदापि तृणं न खादति। गजः कदाचिदपि मांसं न सेवते। एतादृशात् आचरणात् एव पशुपक्षिप्रभृतयः अस्वास्थ्यादिपीडां विना आयुर्मानानुगुणं जीवन्ति। क्षणं विरम्य सः पुनः अवदत्, मानवः तु एवं न व्यवहरति। बुभुक्षायाम् अजातायाम् अपि जिह्वारुचितर्पणार्थम् आहारं सेवते। विवाहसमारम्भादिषु तु मितिम् अतिक्रम्य आहारं सेवमानः सः स्वस्य आरोग्यं स्वयमेव नाशयति। स्वास्थ्यरक्षणं भवति मानवाधीनम् एव। तथापि तत्र न आदरः मानवानाम्। व्यायामादिद्वारा स्वास्थ्यदोषनिवारणं कर्तुं शक्यं, तदपि न करोति सः। अतः एव वदामि, पशुवत् खादनीयम् इति। जनाः आश्चर्येण महात्मनः मुखं दृष्ट्वा भोजने उद्यताः अभवन्। तैः सह उपविश्य भोजनं कुर्वन् महात्मा पुनः अवदत्, अन्नं ब्रह्म, पूज्यं तत्। एकः अपि अन्नकणः न व्यर्थीकरणीयः। सद्विचारपूर्वकं सेवितम् एव अन्नं सत्फलं ददाति। अतः भोजनसमये असद्विचारचर्चा न करणीया इति पूर्वजाः अवदन्। महात्मना बोधितं विचारम् एव स्मरन्तः भक्ताः भोजनं समाप्य तृप्त्या ततः निर्गताः।